శ్రీమాత్రే నమః. దేవీ నారాయణ్యము దశకం 18. शौर्यान्वयेधाशरथिरमेषो रामाभिधो भूद्भरतोऽध जातः ज्येष्ठानुवर्तिः खलु लक्ष्मणश्च शत्रुघ्ननामापि जगद्विधात्री मातृवाक्योज्झितराज्यभोगो रामः सीतः सह लक्ष्मणश्च चरञ्जटावल्कलवानरण्ये गोदावरीतीरमवापदेवी तं वञ्चयन् रावण एत्यमायी जहार सीतां यति रूपधारी रामस्य पत्नी विहरातुरस्य श्रुत्वा विलापं वनमप्यरोधीत् श्रीनारदो भेद्य जगाद रामं रोदसी प्राकृतमर्त्यतुल्यः त्वं रावणं हन्तुमिहावतीर्णः हरे कथं विस्मरसि धमार्या कृते युगे वेदवतीतकन्या हरिं श्रुतिज्ञापतिमाप्तुमैच्छत् सा पुष्करद्वीपगता तदार्थम् एकाकिनी तीव्रतपश्चकारा श्रुता तया भूतशरीरवाक्ते हरिपथिर्भवनी जन्मनि स्यात् निशाम्य तद्वृष्टमनास्तदैव कृत्वा तपस्तत्र निनायकालम् तां रावणः कामशरद्दितः संशकर्ष सा च स्तवनेन देवीं सासाद्य कोपारुणलोचनाभ्यां निरीक्ष्य तं निश्चलमातताना शशापतं च त्वमरे मदर्थे स बान्धवो राक्षसनं क्ष्यसीति संकोणपस्पृष्टमशुद्धदेहां योगेन सद्यो विजहौ सती सा जाता पुनः सा मिथिलेशकन्या काला हरिं त्वां पतिमापदैवात् सा हन्यतां सत्वरमाशरेन्द्रः तन्नाशकालास्तु नमागतश्च तदर्थमाराधय लोकनाथां नवाहयज्ञेन कृतोपवासः प्रसाद्यतामेव सुरानरश्च कामान् लभन्ते शुभमेव ते स्यात् इत्युचिवांसं मुनिमेव राम आचार्यमाकल्प्य स लक्ष्मणस्त्वां सम्पूज्य सुस्मेरमुखीं व्रतेन सिंहाधिरूढां च पुरोददर्श भक्त्या नतं तं धृतमात्थ राम हरिस्त्वमंशेन मदाज्ञयैव जातो नरत्येन दशास्य हत्यै ददामि तच्चक्तिमहं तवेह श्रुत्वा तवोक्तिं स हनुमादधैः साकं कपीन्द्रैः कृतसेतुबन्धः लङ्कां प्रविष्टो हतरावणद्यः पुरीमयोध्यामगमत्स सीतः हा देवी भक्तिर्न हि मे गुरुश्च न चैव वस्तुग्रहणे पटुत्वं सत्सङ्गिती चापि न ते पतन्तु कृपाकटाक्षा मयि ते नमोऽस्तु रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। जय आदिपराशक्ति की जय। जय कामाक्षी। ओम श्रीमात्रे नमः।